श्रीशुक उवाच निशम्य वाचं वदतो मुनेः पुण्यतमां नृप भूयः पप्रच्छ कौरव्यो वासुदेवकथाधृतः। विदुर उवाच स वै स्वयंभुवः सम्राट् प्रियः पुत्रः स्वयंभुवः प्रतिलभ्य प्रियां पत्नीं किं चकार ततो मुने। चरितं तस्य राजर्षे राधिराजस्य सत्तम ब्रूहि मे श्रद्धदानाय विश्वक्सेनाश्रयो ह्यसौ। श्रुतस्य पुंसां सुचिरश्रमस्य ननु वञ्चसा सूरिभिरीडितोऽर्थः यत्तद्गुणानुश्रवणं मुकुन्द पादारविन्दं हृदयेषु येषाम्। श्रीशुक उवाच इति ब्रुवाणं विदुरं विनीतं सहर्षशीर्ष्णश्चरणोपधानं प्रविष्टरोमा भगवत्कथायां प्रणीयमानो मुनिरभ्यचष्ट। मैत्रेय उवाच यदा स्वभार्यया साकं जातः स्वायंभुवो मनुः प्राञ्जलिः प्रणतश्चेदं वेदगर्भमभाषत। त्वमेकः सर्वभूतानां जन्मकृद्वृत्तिदः पिता तथापि नः प्रजानां ते शुश्रूषा केन वा भवेत् तद्विधेहि नमस्तुभ्यं कर्मस्वीड्यात्मशक्तिषु यत्कृत्वेह यशो विश्वग्मुत्र च भवेद्गतिः। ब्रह्मोवाच प्रीतिस्तुभ्यमहं तात स्वस्तिस्ताद्वांशतीश्वर यन्निर्वलीकेन हृधा शाधिमेत्यात्मनार्पितम् एतावत्यात्मजैर्वीर कार्याय पचितिर्गुरौ शक्त्या प्रमत्तैर्गृह्येत सादरं गतमत्सरैः स तपस्यामपत्यानि सदृशान्यात्मनो गुणैः उत्पाद्य शासधर्मेण गाम्यज्ञैः पुरुषं यज परं शुश्रूषणं मह्यं स्यात्प्रजा रक्षया नृप। भगवांस्ते प्रजाभर्तुर्ऋषिकेशोऽनुतुष्यति येषां न तुष्टो भगवान् यज्ञलिङ्गो जनार्दनः तेषां श्रमोऽय पार्थाय यदात्मानादृतः स्वयं। मनुरोवाच आदेशेऽहं भगवतो वर्तयामि वसूदन स्थानं त्विहानुजानीहि प्रजानां मम च प्रभो यदोकः सर्वसत्त्वानां महिमग्नामहंभसि अस्य उद्धरणे यत्नो देवदेव्या विधीयतां। मैत्रेय उवाच परमेष्ठी त्वपां मध्ये तथा सन्नामपेक्षगां कथमेनां समुन्नेष्य इति तद्योधिया चिरं सृजतो मे क्षितिर्वार्भिः प्लाव्यमाना रसां गता अथात्र किमनुष्ठेयमस्माभिः सर्गयोजितैः यस्याहं हृदया दासं स ईशो विदधातु मे इत्यभिध्यायतो नासा विवरात् सहसा नघ वराहतो गुनिर्गात् अङ्गुष्ठः परिमाणकः तस्या विपश्यतः खस्तः क्षणेन किल भारत गजमात्रः प्रववृधे तदद्भुतम् अभून्महत् मरीचि प्रमुखैर्विप्रैः कुमारैर्मनुना सह दृष्ट्वा तत्सौकरं रूपं तर्कयामास चित्रधा किमेतत् सौकरव्याजं सत्वं दिव्यमवस्थितम् अहो बताश्चर्यमिदं नासायामेव विनिस्मृतं दष्टाङ्गुष्ठशिरोमात्रः षडाद्गण्डशिलासमः अपि सुद्भगवानेषु यज्ञो मे खेदयन्मनः इति मीमांसतस्तस्य ब्रह्मणः सहसोनुभिः। भगवान् यज्ञपुरुषो जगर्जागेन्द्रसन्निभः ब्रह्माणं हर्षयामास हरिस्तांश्च द्विजोत्तमान् स्वगर्जितेन ककुभः प्रतिस्वनयता विभुः निशम्यते घर्घरितं स्वखेद क्षयिष्णुमायामयसूकरस्य जनस्तपः सत्यनिवासिनस्ते रभिः पवित्रैर्मुनयो गृह्णन् स्म तेषां सतां वेदवितानमूर्तिर्ब्रह्मावधार्यात्मगुणानुवादं विनद्य भूयो विबुधोदयाय गजेन्द्रलीलो जलमाविवेश उत्क्षिप्तवालः खचरः कठोरः सटा विधुन्वन् खररोमशत्वक् पुराहताभ्रहसितदंष्ट ईक्षा ज्योतिर्बभासे भगवान् महिद्रः घ्राणेन पृथिव्याः पदवीं विजिघ्रन् क्रोडापदेशः स्वयमध्वराङ्गः करालदंष्ट्रोऽप्यकरालदृग्भ्या मुद्वीक्ष विप्रान् गृणतो विषत्कम् सवज्रकूटाङ्गनिपातवेग विशीर्णकुक्षिः स्तनयन्नुदन्वान् उत्सृष्टदीर्घोर्मिभुजैरिवार्तश्चुक्रोश यज्ञेश्वर पाहि मेति खुरहिषुरप्रैर्दरयस्तदाप उत्पारपारं त्रिपरूरसायां तदर्शगां तत्र सुसुप्सुरग्रे यां जीवधानीं स्वयमभ्यदत्त स्वदंष्ट्रयोद्धृत्य महिं निमग्नां स उत्थिते संरुरुचेरसायाः तत्रापि दैत्यं गदया पतन्तं स्वनाभसन्दीपिततीव्रमन्युः जघानरुन्धानमसह्य विक्रमं सलीलयेभं मृगराडिवाम्भसि तद्रक्तपङ्काङ्कितगण्डतुण्डो यथा गजेन्द्रो जगतिं विभिन्दन् तमालनीलं सितदन्तकोट्या श्मामुत्क्षिपन्तं गजलीलयाङ्ग प्रज्ञाय बद्धाञ्जलयोनुवाकैर्विरिञ्च मुख्य उपतस्थुरीशं ऋषय ऊचुः जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः।
यद्रोमगर्तेषु निलिल्युरध्वरास् तस्मै नमः कारणसूकरायते रूपं तवैतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं छन्दांसि यस्य त्वचि बर्हिरोम छन्दांसि यस्य त्वचि बर्हिरोमश् वाज्यं तृषि त्वं घृषु चातुर्होत्रं सृक्तुण्ड आसीत् स्रव ईशनाशयो हृदोदरे चमसाः कर्णरन्ध्रे प्राशित्रमासे ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रम् दीक्षानुजन्मोपसदः शिरोधरं त्वं प्रायणीयोदयनीयदष्ट्रः जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतोः सभ्यावसत्यं चितयो सवोहिते सोमस्तुरेतः सवनान्यवस्थितिः संस्थाविभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टबन्धनः नमो नमस्तेऽखिलमन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्यागुरवे नमो नमः दंष्ट्राग्रकोट्या भगवस्त्वया धृता विराजते भूधरभूसभूधरा यथा वनान्निः सरदोदता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डले नाथ दत्ता धृतेन ते चकास्तशृङ्गोढगणेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतुस्थुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्ये नमसा सह त्वया यस्यां स्वतेजोऽग्निनिवारणावधाः कश्रद्धधीतान्यतमस्तव प्रभो रसां गताया भुव उद्विबर्हणं न विस्मयोऽसौ त्वयि विश्वविस्मये यो माययेदं ससृजेति विस्मयं विधुन्वता वेदमयं निजं वपुर्जनस्तपः सत्यनिवासिनो वयं सटाशिखोद्धूतशिवाम्बुबिन्दुभिर्विमृज्यमाना भृशमीशपाविताः स वै बत भ्रष्टमतिस्तवैषते यः कर्मणां पारमपारकर्मणः यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विदेहिशं मैत्रेय उवाच इत्युपस्थीयमानस्तैर्मुनिभिर्ब्रह्मवादिभिः शल्ये स्वकुराक्रान्त उपाधत्तावितावनिं स इत्थं भगवानुर्वीं विश्वक्सेनः प्रजापतिः रसायालिलयोर्नीताम् अप्सुन्यस्य ययौ हरिः य एवमेतां हरिमेधसो हरेः कथां सुभद्रां कथनीयमायिनः शृण्वीतभक्त्या श्रवयेत वोषतीं जनार्दनोऽस्यासुरधिः प्रसीदति तस्मिन् प्रसन्ने सकलाशिषां प्रभौ किं दुर्लभं ताभिरलं लवात्मभिः अनन्यदृष्ट्या भजतां गुहाशयः स्वयं विधत्ते स्वगतिं परः परां को नाम लोके पुरुषार्थसारवित् पुरा कथानां भगवत्कथासुधाम् आपीयकर्णाञ्जलिभिर्भवापः महो विरज्येत विना नरेतरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे वराहप्रादुर्भावानुवर्णने 13 श्रीकृष्णार्पणमस्तु।